मध्ये स्थितः श्वेतवर्णः शान्तेः सत्यस्य च द्योतकः अस्ति। अणुशास्त्रे, सङ्गणकशास्त्रे, चिकित्साशास्त्रे, अन्तरिक्षशास्त्रे, आयुधशास्त्रे इत्यादिषु विज्ञानस्य विभिन्नेषु क्षेत्रेषु भारतीयैः वैज्ञानिकैः महत् यशः प्राप्तमस्ति। वैज्ञानिकानां तद् धवलं यशः धवलवर्णरूपेण राष्ट्रध्वजस्य मध्ये विलसति। भारतीयं विज्ञानं शान्तिं, प्रगतिं, सुरक्षा च परिपोषयति। जयतु वैज्ञानिकः इति वक्तुम् अस्मान् प्रेरयति ध्वजमध्यस्थितः अयं धवलवर्णः। ध्वजे विराजमानस्य घननीलवर्णस्य चक्रस्य नाम धर्मचक्रम् इति। अस्मिन् चक्रे 24 अराः सन्ति। एतत् चक्रं चलनीयं कर्तव्यपथे वै न विरम सततं चल इति भावं बोधयति। सूर्यः विरामं विना नित्यं सञ्चरति। नदी कष्टानि सहमाना अपि ध्येयं प्रति नित्यं प्रवहति। इदं चक्रं जीवने श्रान्तेः, आलस्यस्य, प्रमादस्य च स्थानं न भवतु इति सन्देशं प्रयच्छति। वयं सर्वेऽपि धन्याः यद् अस्यां पवित्रभूम्यां जन्म प्राप्तवन्तः। वयं पवित्रायाः भारतमातुः नित्यवन्दनं कुर्मः, अस्याः गौरववर्धनार्थं च प्रयत्नं कुर्मः। आगच्छन्तु मिलित्वा सर्वे गायामः।